श्रीमहागौरी स्तोत्रम्। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां। वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं। कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो। क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मातृनेत्रं घ्राणो। कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां। वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं। कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं। डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि
तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो श्वेतवृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो श्वेतवृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि
ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेतवृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेतवृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां
मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो श्वेतवृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो श्वेतवृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं
पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु
मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलं डमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षौ मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरीमातृनेत्रं घ्राणो
कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। इति श्रीमहागौरी स्तोत्रम् एवं कवचं सम्पूर्णम्।